नमस्कार दोस्तों, आज हम सीखेंगे गिनती 1 से लेकर 100 तक और 1 to 100, लेकिन संस्कृत में कैसे बोलते हैं, कैसे लिखते हैं। चलिए शुरुआत करते हैं। एकः, द्वोः, त्रयः, चत्वारः, पञ्च, षट्, सप्त, अष्ट, नव, दश, एकादश, द्वादश, त्रयोदश, चतुर्दश, पंचदश, षोडश, सप्तदश, अष्टादश, नवदश, विंशतिः, एकाविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः, पंचविंशतिः, षड्विंशतिः, सप्तविंशतिः, अष्टाविंशतिः, नवविंशतिः, त्रिंशतः, एकत्रिंशतः, द्वात्रिंशतः, त्रयत्रिंशतः, चतुस्त्रिंशतः, पंचत्रिंशतः, षट्त्रिंशतः, सप्तत्रिंशतः, अष्टात्रिंशतः, एकोनचत्वारिंशतः, चत्वारिंशतः, एकचत्वारिंशतः, द्विचत्वारिंशतः, त्रिचत्वारिंशतः, चतुश्चत्वारिंशतः, पञ्चचत्वारिंशतः, षट्चत्वारिंशतः, सप्तचत्वारिंशतः, अष्टचत्वारिंशतः, एकोनपञ्चाशत्, पंचाशत्, एकपञ्चाशत्, द्विपञ्चाशत्, त्रिपञ्चाशत्, चतुःपञ्चाशत्, पञ्चपञ्चाशत्, षट्पञ्चाशत्, सप्तपञ्चाशत्, अष्टपञ्चाशत्, एकोनषष्टिः, षष्टिः, एकषष्टिः, द्विषष्टिः, त्रिषष्टिः, चतुःषष्टिः, पञ्चषष्टिः, षट्षष्टिः, सप्तषष्टिः, अष्टषष्टिः, एकोनसप्ततिः, सप्ततिः, एकसप्ततिः, द्विसप्ततिः, त्रिसप्ततिः, चतुःसप्ततिः, पञ्चसप्ततिः, षट्सप्ततिः, सप्तसप्ततिः, अष्टसप्ततिः, एकोनाशीतिः, अशीतिः, एकाशीतिः, द्व्यशीतिः, त्रयशीतिः, चतुर्शीतिः, पञ्चाशीतिः, षड्शीतिः, सप्ताशीतिः, अष्टाशीतिः, एकोननवतिः, नवतिः, एकनवतिः, द्विनवतिः, त्रिनवतिः, चतुर्नवतिः, पञ्चनवतिः, षण्णवतिः, सप्तनवतिः, अष्टनवतिः, नवनवतिः, शतमः। धन्यवाद।